श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा। श्रीमद्भागवते प्रथमस्कन्धे पञ्चदशोऽध्यायः। सूत उवाच एवं कृष्णसखः कृष्णः भ्रात्रा राज्ञा विकल्पितः नानाशङ्कास्पदं रूपं कृष्णविश्लेषकर्षितः। सूत उवाच एवं कृष्णसखः कृष्णः भ्रात्रा राज्ञा विकल्पितः नानाशङ्कास्पदं रूपं कृष्णविश्लेषकर्षितः। शोकेन शुष्यद्वदन हृत्सरोजो हतप्रभः विभुं तमेवानुध्यायन् नाशक्नोत् प्रतिभाषितुं। कृच्छ्रेण संस्तभ्य शुचः पाणिना मृज्य नेत्रयोः परोक्षेण समुन्नद्ध प्रणय उत्कण्ठ्यकातरः। सख्यं मैत्रीं सौहृदं च सारथ्यादिषु संस्मरन् नृपमग्रजमित्याह बाष्पगद्गदया गिरा। अर्जुन उवाच वञ्चितोऽहं महाराज हरिणा बन्धुरूपिणा येन मे अपहृतं तेजः देवविस्मापनं महत्। यस्य क्षणवियोगेन लोको ह्यप्रियदर्शनः उक्थेन रहितो ह्येषः मृतकः प्रोच्यते यथा। यत्संश्रयात् द्रुपदगेहमुपागतानां राज्ञां स्वयंवरमुखे स्मरदुर्मदानां तेजोहृदं खलु मयाभिहतश्च मत्स्यः सज्जीकृतेन धनुषाधिगता च कृष्णा। यत्सन्निधावहमु खाण्डवमग्नयेदाम् इन्द्रं च सामरगणं तरसा विजित्य लब्धा सभा मयकृताद्भुतशिल्पमाया दिग्भ्यो हरन् नृपतयो बलिमध्वरेते। यत्तेजसा नृपशिरोङ्घ्रिमहन्मखार्थे आर्योऽनुजस्तव गजायुतसत्त्ववीर्यः तेनाहृताः प्रमथनाथमखाय भूपाः यन्मोजितास्तदनयन् बलिमध्वरेते। पत्न्यास्तवाधिमखक्लृप्तमहाभिषेक श्लाघिष्ठचारुकबरं कितवैः सभायां स्पृष्टं विकीर्य पदयोः पतिताश्रुमुख्या यस्तत् स्त्रियो कृतहतेश विमुक्तकेशाः। यो नो जुगोपवनमेत्य दुरन्दकृच्छ्रात् दुर्वाससोरिरचितादयुताग्रभुक्यः शाकान्नशिष्टमुपयुज्य यतस्त्रिलोकीं तृप्ताममंस्तसलिले विनिमग्नसङ्घः। यत्तेजसाथ भगवान् युधिशूलपाणिः विस्मापितः स गिरिजोस्त्रमदान्निजं मे। अन्येऽपि चाहममुनैव कळेवरेण प्राप्तो महेन्द्रभवने महदासनार्धं तत्रैव मे विहरतो भुजदण्डयुग्मं गाण्डीवलक्षणमरातिवधाय देवाः। सेन्द्राः श्रिता यदनुभाविदमाजमीढ तेनाहमद्यमुषितः पुरुषेण भूम्ना। यद्बान्धव कुरुबलाब्धिमनन्दपारम् एको रथेन ततरेहमतार्यसत्त्वं प्रत्याहृतं बहुधनं च मया परेषां तेजास्पदं मणिमयं च हृतं शिरोभ्यः। यो भीष्मकर्णगुरुशल्यचमूष्वदभ्र राजन्यवर्यरथमण्डलमण्डितासु अग्रेचरो मम विभो रथयूथपानाम् आयुर्मनांसि च दृशा सह ओज आर्च्छते। यद्दोषुमा प्रणिहितं गुरुभीष्मकर्ण नप्तृत्रिगर्तशलसैन्धव बाह्लिकाद्यैः अस्त्राण्यमूखमहिमानि निरूपितानि नोपस्पृशुर्नृहरिदासमिवासुराणि। सौत्ये वृत
कुमतिनात्मदईश्वरो मे यत्पादपद्ममभवाय भजन्ति भव्याः मां श्रान्तवाहमरयो रथिनो भुविष्ठं न प्राहरन् यदनुभावनिरस्तचित्ताः नर्माण्युदाररुचिरस्मितशोभितानि हे पार्थ हेऽर्जुन सखे कुरु नन्दनेति सञ्जल्पितानि नरदेवहृतिस्पृशानि स्मर्तुर्लुठन्ति हृदयं मम माधवस्य शय्यासनाटनविकत्थनभोजनादिषु ऐख्याद्वयस्य ऋतवान् इति विप्रलब्धः सख्युः सखेव पितृवत्तनयस्य सर्वं सेहे महान्महितया कुमतेरघं मे सोऽहं नृपेन्द्ररहितः पुरुषोत्तमेन सख्या प्रियेण सुहृदा हृदयेन शून्यः अध्वन्युरुक्रमपरिग्रहमङ्गरक्षन् गोपैरसद्भिरबलेव विनिर्जितोऽस्मि तद्वै धनुस्त इषवः सरथो हयास्ते सोऽहं रथी नृपतयो यत आनमन्ति सर्वं क्षणेन तदभूदसदीशरिक्तं भस्मन्हुतं कुहकराद्धमिवोक्तमूष्यां राजन् त्वयाभिपृष्टानां सुहृदां नः सुहृत्पुरे विप्रशापविमूढानां निघ्नतां मुष्टिभिर्मितः वारुणीं मदिरां पीत्वा मदोन्मथितचेतसाम् अजानताम् इवान्योन्यं चतुःपञ्जावशेषिताः प्रायेणैतद्भगवत ईश्वरस्य विचेष्टितं मिथो निघ्नन्ति भूतानि भावयन्ति च यन्मिथः जलौकसां जले यद्वन् महान्तोदन्त्यनीयसः दुर्बलान् बलिनो राजन् महान्तो बलिनो मिथः एवं बलिष्ठैर्यदुभिः महद्भिरितरान् विभुः यदून् यदुभिरन्योन्यं भूभारान् सञ्जहारः देशकालार्थयुक्तानि हृत्तापोपशमानि च हरन्ति स्मरतश्चित्तं गोविन्दाभिहितानि मे सूत उवाच एवं चिन्तयतो जिष्णोः कृष्णपादसरोरुहं सौहार्देनातिगाढेन शान्तासीद्विमलामतिः वासुदेवाङ्घ्र्यनुध्यान परिबृंहितरंहसा भक्त्या निर्मथिताशेष कषायधिषणोऽर्जुनः गीतं भगवता ज्ञानं यत्तत्सङ्ग्राममूर्धनि कालकर्मतमोरुद्धं पुनरध्यगमत् विभुः विशोको ब्रह्मसम्पत्त्या सञ्छिन्नद्वैतसंशयः लीनप्रकृतिनैर्गुण्यात् अलिङ्गत्वादसम्भवः निशम्य भगवन्मार्गं संस्थां यदुकुलस्य च स्वः पथाय मतिं चक्रे निभृतात्मा युधिष्ठिरः पृथाप्यनुश्रुत्य धनञ्जयोदिदं नाशं यदूनां भगवद्गतिं च ताम् एकान्तभक्त्या भगवत्यधोक्षजे निवेशितात्मोपररामसंसृतेः यया हरद्भुवो भारं तां तनुं विजहावजः कण्टकं कण्टकेनेव द्वयं चापीशितुः समं यथा मत्स्यादिरूपाणि धत्ते जह्यात् यथा नटः भूभारः क्षपितो येन जहौ तच्च कळेवरं यदा मुकुन्दो भगवानिमां महीं जहौ स्वतन्वा श्रवणीयसत्कथः तदा हरे वा प्रतिबुद्धचेतसाम् अधर्महेतुः कलिरन्ववर्तत युधिष्ठिरस्तत्परिसर्पणं बुधः पुरे च राष्ट्रे च गृहे तथात्मनि विभाव्य लोभानृतजिह्महिंसनादि अधर्मचक्रं गमनाय पर्यधात् स्वराट् पौत्रं विनयनम् आत्मनः सुसमं गुणैः
तोयनीव्याः पतिं भूमेः अभ्यषिञ्चत् गजाह्वये मथुरायां तथा वज्रं शूरसेनपतिं ततः प्राजापत्यां निरूप्येष्टिम् अग्नीनपिपदीश्वरः विसृज्य तत्र तत्सर्वं दुकूलवलयादिकं निर्ममो निरहङ्कारः सञ्छिन्नाशेषबन्धनः वाचं जुहाव मनसि तत्प्राण इतरे च तं मृत्यावपानं सोत्सर्गं तं पञ्चत्वे जुजोहवीत् त्रित्वे हुत्वाथ पञ्चत्वं तच्चैकत्वे जुहोन्मुनिः सर्वमात्मन्यजुहवीत् ब्रह्मण्यात्मानमव्यये क्षीरवासा निराहारः बद्धवाङ्मुक्तमूर्धजः दर्शयन्नात्मनो रूपं जडोन्मत्तपिशाचवत् अनपेक्षमाणो निरगाद असृण्वन् बधिरो यथा उदीचीं प्रविवेशाशां गतपूर्वां महात्मभिः हृदि ब्रह्म परं ध्यायन् नावर्तेत यतो गतः सर्वे तमनुनिर्जग्मुः भ्रातरः कृतनिश्चयाः कलिनाधर्ममित्रेण दृष्ट्वा स्पृष्टाः प्रजा भुवि ते साधुकृतसर्वार्था ज्ञात्वात्यन्तिकम् आत्मनः मनसा धारयामासुः वैकुण्ठचरणाम्बुजं तद्ध्यानोद्रिक्तया भक्त्या विशुद्धधिषणाः परे तस्मिन्नारायणपदे एकान्तमतयो गतिम् अवापुर्दुरवापां ते असद्भिर्विषयात्मभिः विधूतकल्मषास्थाने विरजेनात्मनैव हि विदुरोऽपि परित्यज्य प्रभासे देहमात्मवान् कृष्णावेशेन तच्चित्तः पितृभिः स्वक्षयं ययौ द्रौपदी च तदाज्ञाय पतीनामनपेक्षतां वासुदेवे भगवति ह्येकान्तमतिरापतम् यश्रद्धयैतद्भगवत्प्रियाणां पाण्डोः सुतानाम् इति सम्प्रयाणं शृणोत्यलं स्वस्त्ययनं पवित्रं लब्ध्वा हरौ भक्तिम् उपैति सिद्धिं यश्रद्धयैतद्भगवत्प्रियाणां पाण्डोः सुतानाम् इति सम्प्रयाणं शृणोत्यलं स्वस्त्ययनं पवित्रं लब्ध्वा हरौ भक्तिम् उपैति सिद्धिम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे पाण्डवस्वर्गारोहणं नाम पञ्चदशोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा।